विरामकाले सखीनां सम्भाषणम्। हे पावनी, हेलो। हे आश्रिते, त्वं वा? नमस्ते। अस्तु, भवती कथमसि? अहं सम्यक् अस्मि, त्वं कथमसि? अहं सम्यक् अस्मि। अस्तु, एषा तव सखी वा? आम्, एषा मम सखी सात्विका। त्वं कथमसि? अहं सम्यक् अस्मि। अस्तु पावनी, भवती अधुना कुत्र पठति? अहं सम्प्रदायपाठशालायां पठामि। भवती कुत्र पठति? अहमपि सम्प्रदायपाठशालायां पठामि। सम्प्रदायपाठशाला, का सा पाठशाला? तां पाठशालां श्री विजयेन्द्रसरस्वतीस्वामिनः एव स्थापितवन्तः। सा पाठशाला श्री काञ्चीकामकोटिपीठस्य आध्वर्ये चलति। अस्तु पावनी, तव पाठशालायाः अपूर्वतां वद। सङ्गीतं, संस्कृतं, सम्प्रदायः च इत्येषाम् अधिकं प्राधान्यम् अस्ति। सा एव अस्माकं पाठशालायाः अपूर्वता। हे भवती जानाति वा? अस्माकं पाठशालायां प्रतिदिनं संस्कृतकक्षायां संस्कृते एव सम्भाषणं कुर्मः। ओ, भाग्यमेव। अस्तु, वयं पानीपुरी नाम जलपूरिकां खादिष्यामः वा? हे न आश्रिता, किमर्थम्? अस्माकं पाठशालायां पलाण्डुं न खादामः, केवलं सात्विकाहारम् एव खादामः। अस्तु पावनी, तव पाठशालायाः इतोपि विशेषान् वद। अस्माकं पाठशालायां पूजां, गानं, वीणा, वयलिन्, अमरकोशश्लोकान् च प्रतिदिनम् अभ्यासनं कुर्मः। ओ, अस्तु, तव वस्त्रधारणमपि सम्प्रदायविधाने भविष्यति वा? आम्, निश्चयेन भोः। प्रतिदिनं वयं सम्प्रदायवस्त्रम् एव धरामः। ओ पावनी, तव पाठशालायां लौकिकविद्याः अपि सन्ति वा? आम्, अस्माकं पाठशालायां तेलुगु, आङ्ग्लं, गणितं, शास्त्रं, विज्ञानं च सन्ति। अस्तु, वयं मम गृहं गत्वा भोजनं करिष्यामः वा? आम्, गच्छामः। अम्बा, पश्यतु, मम सख्यौ आगतवत्यौ। स्वागतं। भवत्यौ कथं स्तः? आवां सम्यक् स्तः। माता, जानासि वा? तौ सम्प्रदायपाठशालायां पठतः। महापेरिवा स्वामिनः अनुग्रहं सदा अस्माकं कृते अस्ति। एतत् अस्माकं पूर्वजः सुखसमेव किल? आम्, सत्यमेव पावनी। अहमपि सम्प्रदायपाठशालायां पठितुम् इच्छामि। चिन्ता मास्तु आश्रिता, अग्रिमवर्षे अड्मिशन्स् सन्ति, भवती आगत्य अड्मिशन् स्वीकरोतु। आम्, करिष्यामः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः, प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। हे, किं गायतः? अस्माकं पाठशालायां प्रतिदिनं भोजनसमये एतत् श्लोकं गायामः। ओ, अस्तु, करिष्यामः। माता, किञ्चित् व्यञ्जनम् आवश्यकम्। मह्यमपि माता। माता, किञ्चित् क्वथितम् आवश्यकम्। अस्तु, पर्याप्तम्। धन्यवादः माता। व्यञ्जनं, क्वथितं च अतिमधुरं स्तः। अस्तु आश्रिता, समयः अभूत्, वयं गच्छामः। अस्तु, राम पावनी। हे, पश्यतु पावनी। वदतु सात्विका। प्रारम्भे आश्रिते हेलो इति उक्तवती, अधुना राम इति उक्तवती। सम्यक् परिवर्तनं खलु? तदेव अस्माकं सम्प्रदायपाठशालायाः वैशिष्ट्यतम्। अतः सर्वे मम पाठशालाम् आगच्छतु। निश्चयात् विरमामः, पुनः मेलिष्यामः। जय श्रीराम संस्कृतम्। धन्यवादः। सायंकाले क्रीडाङ्गणम् इदानीं भोजनमासीत्। क्रीडा सायंकाले क्रीडा इति दिनचर्या, सम्प्रदायपाठशालायाः दिनचर्या इति कार्यक्रमः। सायंकाले क्रीडाङ्गणम्, अनन्तरं रात्रौ शयनं। तदानीं समयस्य वादने, अष्टवादने, नववादने इति दिनचर्या। अनन्तरं पाकः सर्वं गीतं प्रातः एव। धन्यवादः।